विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परब्धे परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवक्रतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुभदोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणो प्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयोगो महामखः नक्षत्रमे नक्षत्रे क्षमक्षामः समीर